कथामाला कथामाला पञ्चतन्त्रं कथाः पञ्चतन्त्रं कथा श्रोतुम् आगच्छन्तु भो। नमस्ते। जगत्प्रसिद्धाः पञ्चतन्त्रकथाः के वा न जानन्ति? पण्डितेन विष्णुशर्मणा रचितं नीतिसाराणां कथानां समाहारभूतं भवति पञ्चतन्त्रम्। तत्र पञ्चतन्त्राणि सन्ति। मित्रलाभः, मित्रभेदः, काकोलुकीयं, लब्धप्रणाशः, अपरीक्षितकारकं च भवन्ति। अमरशक्ति महिलारोप्यनामकस्य राष्ट्रस्य राजा आसीत्। तस्य पुत्राः मूर्खाः आसन्। विष्णुशर्मा तान् पशुपक्ष्यादीनां कथानां साहाय्येन बुद्धिमतः अकारयत्। तां कथां श्रोतुम् उत्सुकाः वा? अस्तु बालाः, कथामालाद्वारा पञ्चतन्त्रकथाः शृण्वन्तु।